ॐ विश्वस्मै नमः। ॐ विष्णवे नमः। ॐ वसट्काराय नमः। ॐ भूतभव्यभवत्प्रभवे नमः। ॐ भूतकृते नमः। ॐ भूतभृते नमः। ॐ भावाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमाये गतये नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविदां नेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नारसिंहवपुषे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वाय नमः। ॐ शिवाय नमः। ॐ स्थाणवे नमः। ॐ भूतादये नमः। ॐ निधये अव्ययाय नमः। ॐ संभवाय नमः। ॐ भावनाय नमः। ॐ भर्त्रे नमः। ॐ प्रभवाय नमः। ॐ प्रभवी नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ संभवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महास्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुरुत्तमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ स्थविष्ठाय नमः। ॐ स्थवीराय ध्रुवाय नमः। ॐ आग्रहाय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रतरदनाय नमः। ॐ प्रभूताय नमः। ॐ त्रिककुब्धाम्ने नमः। ॐ पवित्राय नमः। ॐ मङ्गलपराय नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। ॐ मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विकर्मिणे नमः। ॐ धन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। ॐ अनुत्तमाय नमः। ॐ दुराधर्षाय नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मवते नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ शरमणे नमः। ॐ विश्वरेतसे नमः। ॐ प्रजाभवाय नमः। ॐ अहने नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वादये नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ आत्मने नमः। ॐ सर्वयोगविनिसृताय नमः। ॐ वसवे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ विष्णवे नमः। ॐ विश्वस्मै नमः। ॐ विष्णवे नमः। ॐ वसट्काराय नमः। ॐ भूतभव्यभवत्प्रभवे नमः। ॐ भूतकृते नमः। ॐ भूतभृते नमः। ॐ भावाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमाये गतये नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविदां नेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नारसिंहवपुषे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वाय नमः। ॐ शिवाय। शिवाय नमः। ॐ स्थाणवे नमः। ॐ भूतादये नमः। ॐ निधये अव्ययाय नमः। ॐ संभवाय नमः। ॐ भावनाय नमः। ॐ भर्त्रे नमः। ॐ प्रभवाय नमः। ॐ प्रभवी नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ संभवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महास्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुरुत्तमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ स्थविष्ठाय नमः। ॐ स्थवीराय ध्रुवाय नमः। ॐ आग्रहाय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रतरदनाय नमः। ॐ प्रभूताय नमः। ॐ त्रिककुब्धाम्ने नमः। ॐ पवित्राय नमः। ॐ मङ्गलपराय नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। ॐ मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विकर्मिणे नमः। ॐ धन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। ॐ अनुत्तमाय नमः। ॐ दुराधर्षाय नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मवते नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ शरमणे नमः। ॐ विश्वरेतसे नमः। ॐ प्रजाभवाय नमः। ॐ अहने नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वादये नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ आत्मने नमः। ॐ सर्वयोगविनिसृताय नमः। ॐ वसवे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ विष्णवे नमः। ॐ विश्वस्मे नमः। ॐ विष्णवे नमः। ॐ वसट्काराय नमः। ॐ भूतभव्यभवत्प्रभवे नमः। ॐ भूतकृते नमः। ॐ भूतभृते नमः। ॐ भावाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमाये गतये नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविदां नेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नारसिंहवपुषे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वाय नमः। ॐ शिवाय नमः। ॐ स्थाणवे नमः। ॐ भूतादये नमः। ॐ निधये अव्ययाय नमः। ॐ संभवाय नमः। ॐ भावनाय नमः। ॐ भर्त्रे नमः। ॐ प्रभवाय नमः। ॐ प्रभवी नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ संभवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महास्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुरुत्तमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ स्थविष्ठाय नमः। ॐ स्थवीराय ध्रुवाय नमः। ॐ आग्रहाय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रतरदनाय नमः। ॐ प्रभूताय नमः। ॐ त्रिककुब्धाम्ने नमः। ॐ पवित्राय नमः। ॐ मङ्गलपराय नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। ॐ मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विकर्मिणे नमः। ॐ धन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। ॐ अनुत्तमाय नमः। ॐ दुराधर्षाय नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मवते नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ शरमणे नमः। ॐ विस्वरेतसे नमः। ॐ प्रजाभवाय नमः। ॐ अहने नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वादये नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ आत्मने नमः। ॐ सर्वयोगविनिसृताय नमः। ॐ वसवे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ विष्णवे नमः। ॐ विश्वस्मे नमः। ॐ विष्णवे नमः। ॐ वसट्काराय नमः। ॐ भूतभव्यभवत्प्रभवे नमः। ॐ भूतकृते नमः। ॐ भूतभृते नमः। ॐ भावाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमाये गतये नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविदां नेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नारसिंहवपुषे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वाय नमः। ॐ शिवाय नमः। ॐ स्थाणवे नमः। ॐ भूतादये नमः। ॐ निधये अव्ययाय नमः। ॐ सम्भवाय नमः। ॐ भावनाय नमः। ॐ भर्त्रे नमः। ॐ प्रभवाय नमः। ॐ प्रभवी नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ सम्भवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महास्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुरुत्तमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ स्थविष्ठाय नमः। ॐ स्थवीराय ध्रुवाय नमः। ॐ आग्रहाय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रतरदनाय नमः। ॐ प्रभूताय नमः। ॐ त्रिककुब्धाम्ने नमः। ॐ पवित्राय नमः। ॐ मङ्गलपराय नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। ॐ मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विकर्मिणे नमः। ॐ धन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। ॐ अनुत्तमाय नमः। ॐ दुराधर्षाय नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मवते नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ शरमणे नमः। ॐ विस्वरेतसे नमः। ॐ प्रजाभवाय नमः। ॐ अहने नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वादये नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ आत्मने नमः। ॐ सर्वयोगविनिसृताय नमः। ॐ वसवे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ विष्णवे नमः।